ओंकार बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मुख्यदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदम् मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वं अस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणि सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं। बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण षष्ठ स्कंध सप्तदश अध्याय। चित्रकेतुंकु पार्वतींकर अभिशाप। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं भङ्गुं लङ्घयते गिरिं यत्कृपातं अहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। श्रीशुक उवाच जथश्चान्तरहितोऽनन्तस्य कृत्वादिशे नमः। विद्याधरचित्रकेतुश्चचार गगनेचरः सलक्षं वर्षलक्षाणाम् अव्याहत बलेन्द्रिय स्तूयमानो महायोगी मुनिभिः सिद्धचारणैः। कुलाचलेन्द्रद्रोणीषु नानासङ्कल्पसिद्धिषु रेमे विद्याधरस्त्रीभिर्गापयन् हरिमीश्वरम्। एकदा स विमानेन विष्णुदत्तेन भास्वता गिरिशं ददृशे गच्छन् परितं सिद्धचारणैः। आलिङ्ग्याङ्गीकृतां देवीं बाहुना मुनिसंसदि उवाच दिव्या शृण्वत्या जहासोच्चैस्तदन्तिके। चित्रकेतुरुवाच एष लोकगुरुः साक्षात् धर्मं वक्ता शरीरिणाम् आस्ते मुख्यसभायां वै मिथुनी भूयभार्यया। जटाधर तीव्रतपा ब्रह्मवादी सभापति अंगीकृत्य स्त्रियं चास्ते गतः हि प्राकृतो यथा। प्रायशः
प्राकृताश्चापि स्त्रियं रहसि बिभ्रति अयं महाव्रतधरो बिभर्ति सदसि स्त्रियम्। श्रीशुक उवाच भगवानपि तच्छ्रुत्वा रहस्यागाधीर्नृप तूष्णीं बभूव सदसि शब्दाश्च तदनुव्रतः इत्यतत् बीर्यविदुषी ब्रुवाणे भवशोभनं वृषाः देवी दृष्टाय निर्जितात्माभिमानिने। पार्वत्युवाच अयं किमधुना लोके शास्तादण्डधरः प्रभुः अस्मद्विधानां दुष्टानां निर्लज्जानां च विप्रकृत् न वेदधर्मं किलं पद्मजोनि निर्बन्धपुत्रा भृगुनारदाद्या न वै कुमार कपिलो मनुश्च जनो निषिद्धन्तिर्वर्तिनं हरम्। एषा मनोध्येयपदाब्दयुक्तं जगद्गुरुं मङ्गलमङ्गलं स्वयं यः क्षत्रबन्धु परिभूय सूरीन् प्रशास्ति धृष्टस्वदयं विदण्ड्यः नायर्महर्ति वैकुण्ठपादमूलोपसमर्पणं सम्भावितमति स्तब्धः साधुभिः पर्यपासितम्। अतः पापीयसीं योनिम् आसुरीं जाहि दुर्मते जथेह भूयो महता न कर्ता पुत्रकिल्बिषम्। श्रीशुक उवाच एवं सप्तचित्रकेतुर्विमानात् अवरुह्य स प्रसादयामास सतीं मूर्ध्ना नम्रेण भारत। चित्रकेतुरुवाच प्रतिगृह्णामि ते शापम् आत्मनोऽञ्जलिनाम्बिके देवैर्मर्त्याय यत्प्रोक्तं पूर्वदिष्टं हितस्य तत् संसारचक्र एतस्मिन् जन्तुरज्ञानमोहित भ्राम्यन् सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वदा नैवात्मानो पुरश्चापि कर्ता स्यात् सुखदुःखयोः कर्तारं मन्यते प्राज्ञ आत्मानं परमेव च गुणप्रवाह एतस्मिन् कः शापः को ननुग्रहः कः स्वर्गो नरकः को वा किं सुखं दुःखमेव वा एकः सृजति भूतानि भगवान् आत्ममायया येषां बन्धं च मोक्षं च सुखं दुःखं च निष्कळम् न तस्य कश्चिद्दयितः प्रतीपो न ज्ञाति बन्धुर्न परो न च स्वः समस्य सर्वत्र निरञ्जनस्य सुखेन रागः कुत एव रोषः तथापि तत्शक्तिविसर्ग येषां सुखाय दुःखाय हिताहिताय बन्धाय मोक्षाय च मृत्युजन्मनो शरीरिणां संश्रुतये कल्पते अथ प्रसादयेन त्वां शापमोक्षाय भामिनी जन्मन्यसे असाधुक्तं मम तत्क्षम्यतां सती। श्रीशुक उवाच इति प्रसाद्य गिरिशौ चित्रकेतुररिन्दम जगाम स्वविमानेन पश्यतो स्मयतोस्तयो ततस्तु भगवान् रुद्रो रुद्राणीमिदमब्रवीत् देवर्षि दैत्यसिद्धानां पार्षदानां तस्मिन्नताम्। श्रीरुद्र उवाच दृष्टवत्य शुश्रूषॄणि हरेरद्भुतकर्मणः महात्म्यं भृत्यभृत्यानां निःस्पृहाणां महात्मनां नारायण पराः सर्वे न कुतश्चन बिभ्यति स्वर्गापवर्गनरके स्वपि तुल्यार्थदर्शिनः देहिनां देहसंयोगात् द्वन्द्वान् ईश्वरलीलया सुखं दुःखं मृतिर्जन्म शापोऽनुग्रह एव च अविवेककृतः पुंसो व्यर्थभेद इवात्मनि गुणदोष विकल्पश्च भिदेव सृजीवत्कृत
वासुदेवे भगवती भक्तिमुद्वहतां नृणां ज्ञानो वैराग्यवीर्याणां देह कश्चित् व्यपाश्रयः नाहं विरञ्चिनः कुमारनारदौ न ब्रह्मपुत्रा मुनयः सुरेशा विदामजस्य हितमं सका न तत्स्वरूपं पृथक् सविमानिनः न ह्यस्याप्ति प्रियः कश्चिन्नाप्रियः स परोऽपि वा आत्मत्वात् सर्वभूतानां सर्वभूतप्रियो हरिः तस्य चायं महाभाग चित्रकेतुः प्रियोऽनुव सर्वत्र समदृक्सन्तो जयं चैवाच्युतप्रियः तस्मान्न विस्मयः कार्यः पुरुषेषु महात्मसु महापुरुषभक्तेषु सन्तेषु समदर्शिषु श्रीशुक उवाच इति श्रुत्वा भगवतः शिवसौम्याभिभाषितं बभूव शान्तधि राजन् देवी विगतविस्मया इति भागवतो देव्याः प्रतिशप्तुमलन्तमः मूर्ध्ना सञ्जगृहे शापम् एतावत् साधुलक्षणम् यज्ञे त्वष्टुर्दक्षिणाग्नौ दानवीं योनिमाश्रितः वृत्र इत्यभिविख्यातो ज्ञानो विज्ञानसंयुतः एतत्ते सर्वमख्यातं जन्मात्मं परपृच्छसि वृत्रस्य सुरजातेश्च कारणं भगवन्मते इतिहासम् इमं पुण्यं चित्रकेतोर्महात्मनः महात्म्यं विष्णुभक्तानां श्रुत्वा बन्धात् विमुच्यते जयेतत् प्रातरुत्थाय श्रद्धया वाग्जतः पठेत् इतिहासं हरिं श्रुत्वा सजाति परमां गतिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतुशापो नाम सप्तदशोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमम् यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।